ॐ नमो भगवते वासुदेवाय। कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपः स्त्रीपरिवेष्टितो विजयते गोपालचूडामणिं यं प्रवदन्त मनुपेतमपेतकृतं द्वैपायनो विरहकातराजुहाव पुत्रेति तन्मयतया तरवो विनेदुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे वृथासुतम्। अथ श्रीमद्भागवतमाहात्म्यम् अथ प्रथमोऽध्यायः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। यं प्रभजन्तमनुपेतमपेतकृतं द्वैपायनो विरहकातराजुहाव पुत्रेति तन्मयतया तरवो विनेदोस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। निमिषेषु तमासीनम् अभिवाद्य महामतिं कथामृतरसस्वादु कुशल शौनको ब्रवीत्। शौनक उवाच अज्ञानान्धन्तविध्वंस कोटिसूर्यसमप्रभो सुताख्यायिकथासारं मम कर्णरसायनं। भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् मायामोहनिरासश्च वैष्णवे कथय क्रियते कथम्। इह घोरे कलौ प्रायो जीवांसां सुरतां गतः क्लेशाक्रान्तः तस्यैव शोधने किं परायणम्। श्रेयसां यद्भवत् श्रेयो पावनानां च पावनं कृष्णप्राप्तिकरं सत् साधनं तद्वदाधुना। चिन्तामणिर्लोकसुखं सुरुद्रं स्वर्गसम्पदं प्रयच्छति गुरुप्रीतो वैकुण्ठं योगिदुर्लभं। सुत उवाच प्रीतिशौनकचित्ते ते यतो वच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं भक्त्योगवर्धनं यच्च कृष्णसन्तोषहेतुकं तदहं ते विधास्यामि सावधानतया शृणु। कालव्यालमुखाग्रास त्रासनिर्णासहेतवे श्रीमद्भागवतं शास्त्रं कलौ किरेण भासितम्। एतस्मादपरं किञ्चिन् मम शुद्धं न विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। परीक्षिते कथां वक्तुं सभायां संस्थे सुखे सुधाकुम्भं गृहीत्वैव देवास्तत्र समागतं। शुकं नत्वा वदन् स्वर्गे सर्वे स्वकार्यकुशलासुराः कथा सुधां प्रयक्षास गृहीत्वैव सुधामिमाम्। एवं विनिमये जाते सुधां राज्ञपर्पीयतां परपास्याम वयं सर्वे श्रीमद्भागवतामृतम्। क्व सुधा क्व कथा लोके क्व काच क्व मणिर्महान् ब्रह्मरातो विचार्यैवं तदा देवाञ्जस जहास। अभक्तां तां स विज्ञाय
न ददौ स कथामृतां श्रीमद्भागवती वार्ता सुराणामपि दुर्लभाम् राज्ञो मोक्षं तथा वीक्ष्य पुरा धातापि विस्मितः सत्यलोके तुलां बधोः तोलय साधनान्यजः लघुन्यन्यानि जातानि गौरवेणैयं महत् तदा ऋषिगणाः सर्वे विस्मयं परमं ययो मेनिरे भगवद्रूपं शास्त्रं भागवतं कलौ पठनात् श्रवणात् सद्यो वैकुण्ठफलदायकं सप्ताहेन श्रुतं चैतत् सर्वथा मुक्तिदायकं शनकादिपुरा प्रोक्तं नारदाय दयापरहे यद्यपि ब्रह्मसम्बन्धात् श्रुतमेतत् सुरर्षिणः सप्ताह श्रवणाभिधि कुमारैस्तस्य भाषितं शौनक उवाच लोकविग्रहमुक्तस्य नारदस्य स्थिरस्य च विधि सर्वकृतः प्रीतिः संयोगः कुत्रतैः सह श्रुत उवाच अत्र ते कृतयिष्यामि भक्तियुक्तं कथानकं सुखेन मम यत् प्रोक्तं रहस्यं विचार्य च एकदा हि विशालायां चत्वारसे ऋषयो मला सत्सङ्गार्थं समायाता ददृशुस्तत्र नारदं कुमार ऊचुः कथं ब्रह्माण्डिना मुखः कुतः चिन्तातुरो भवान् त्वरितं गम्यते कुत्र कुतः च गमनं तव इदानीं सुनचित्तोऽसि गतवेत्तो यथा जनः तवेदं मुक्तसङ्गस्य नोचितं वद कारणं नारदोवाच अहं तु पृथ्वीं यातो ज्ञात्वा सर्वोत्तमामिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुवन्दनम् एवमादिषु तीर्थेषु भ्रममाण इतस्ततः नापश्यं कुतचिच्छर्म मनः सन्तोषकारकं कलिना धर्ममित्रेण धरेयं बाधिताधुना सत्यं नास्ति स तपः शौचं दया दानं न विद्यते उदरं मरिडो जीवा बारकाकुटभाषिणः मन्दासु मन्दमतयो मन्दभाग्या उपद्रुता पाखण्डनिरता सन्तो विरक्ताः सपरिग्रहाः तरुणी प्रभुता गेहे श्यालको बुद्धिदायकः कन्या विक्रयणो लोभाद् दम्पतीनां च कल्कनहाम् आश्रमाय वने रुद्धाः तीर्थानि सरितस्तथा देवता यत्र नात्यत्र दुष्टैर्नष्टानि भूरिशः न योगी न वसिद्धो वा न ज्ञानी सत्क्रियो नरः कलिदा वानलेर्नाद्य साधनं भस्मतां गतः अट्टाशूलाजना पदा शिवशूलादिजातयः कामिन्य केशशूलिन्य सम्भवन्ति कलाभिः एवं पश्यन् कलर्दोषान् पर्यटन्नवनी महं यमुना तटमापन्नो यत्र लीला हरेरभूत् तत्राश्चर्यमयां दृष्टां सूर्यतां तन्मुनीश्वरः एकदा तरुणी तत्र निषण्डा खिन्नमानसः वृद्धौ तौ पतितौ पार्श्वे निःश्वसन्ता वचेतनौ शुश्रूषन्ति प्रबोधन्ते रुदति च तयोः पुरः दिशदेक्षु निरीक्षन्ते रक्षितारं निजं वपुः बीजमाना सहस्रतेभिर्बोध्यमाना मुहुर्मुहुर् दृष्ट्वा तुराद्गतं सोऽहं कौतिकेन तदन्तिकं मां दृष्ट्वा चोदिता बाला विह्वला चाब्रवीदवचः बालोवाच भो साधो क्षणं दृष्ट मच्चिन्तामपि नाशय दर्शनं तव लोकस्य सर्वथा घरं परम् बहुधा तव वाक्येन दुःखा शान्तिर्भविष्यति यदा भाग्यं भवेत् भूरि भवतो दर्शनं तव तदा नारद उवाच काशी त्वं काव्यमौ चेमा नार्यका पद्मलोचनः वद देवी सविस्तारं स्वस्य दुःखस्य कारणं बालोवाच अहं भक्तिरिति ख्याता इमौ मे तनयो मतौ ज्ञानवैराग्यमानौ कालयोगेन जर्जरौ गङ्गाधारसहितश्चेव मत्सेवार्थं समागतः तथापि न समे श्रेयः सेविताया सुरैरपि इदानीं शृणुमद्वार्तां सचितस्तं तपोधनः वार्ता मे वितताप्यस्ति तां श्रुत्वा सुखमावह उत्पन्ना दर्पणे सामृद्धिं कर्णाटके गतः क्वचित् महाराष्ट्रे गुर्जरे जीर्णतां गतः तत्र घोरकलिर्योगात्
पाखण्डै खण्डिताङ्गकः दुर्बलां चिरां याता गोत्राभ्यं सह मन्दतां वृन्दावनं पुनः प्राप्य नवीनेव सुरूपिणीं जातां युवतीं सम्यग् पृष्ठरूपा तु साम्प्रतम् इमौ तु सैतावत्र सुतौ मे क्लिश्यत श्रीमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जरठत्तं समायातौ तेन दुःखेन दुःखिता साहं तु तरुणे कस्मात् श्रुतो वृद्धाभिमौ कुतः त्रयणं सचारित्वाद् वैपरीत्यां कुतः स्थितां घटते जरठा माता तरुणौ तनयावितिः अतः सोतामितात्मानं विस्मयाभीष्टमानसा बत योगी निधे धीर्माधिमन् कारणं चात्र किं भवेद् नारदोवाच ज्ञानेनात्मनि पश्यामि सर्वमेतत्तवा नघे न विषादस्त्वया कार्यो हरिशं ते करिष्यति सुतोवाच क्षणमात्रेण तज्ज्ञात्वा वाक्यमुचे मुनीश्वरः नारदोवाच शृणुष्व वैतो बालयुगोऽयं दर्णाकलिः तेन लुप्त सदाचारो योगमार्गस्तपांसि च जनाघासुरायन्ते शास्त्रदुष्कर्मकारिणः इह सन्तो विषीदन्ति परिसन्ति इह साधवः दैत्ये धैर्यं तु यो धीमान् सधीर पण्डितोऽथवा अप्रीस्या नवलोक्ययं शेषभार्यकरीधराः वर्षे वर्षे कर्म जाता मङ्गलं नापि दृश्यते न त्वामपि सुतैक साकं कोऽपि पश्यति साम्प्रतम् उपेक्षितानुरागान्धैर्जर्जरत्वेन संस्थितः वृन्दावन संयोगात् पुनस्तं तरुणी नवः धन्यं वृन्दावनं तेन भक्तिर्नित्यति यत्र च अत्र ग्रहका भावन् न चरामपि कुञ्चतः किञ्चिदात्मसुखे नेह प्रासोक्तिर्मन्यते नयः भक्तिरोवाच कथं परिचिता राज्ञा स्थापितो यशसि कली पर्वित्य तु कलौ सर्वा शारकुत्र गतो महान् करुणापरेण हरिणाप्यधर्मका कथमीक्षते इत्थं मे संशयं सिन्धि तद्वाचा सुखितास्म्यहम् नारदोवाच यदि पृष्ठत्वया बाले प्रेम तश्रवणं कुरु सर्वं वक्ष्यामि ते भद्रे कसलं ते गमिष्यति यदा मुकुन्द भगवान् क्षमां त्यक्त्वा स्वपदां गतः तद्दिनात् कलिरायातः सर्वसाधनबाधकः दृष्टो दिग्विजये राज्ञा दीनवत्सनं गतः न मया मारणे योऽयं सारङ्ग इव सारभोग यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभते सम्यक् कलौ केशवकीर्तनात् एकाकारकले दृष्ट्वा संसावत्सारनिरसं विष्णुरा तथापि तवान् कलिदानं सुखाय सह कुकर्माचरणसारं सर्वतो निर्गतोऽधुना पदार्था संस्था भूमौ बीजहीनास्तु सा यथा विप्रैर्भागवती वार्ता गेहे गेहे जने जने कारिताकरणलोभेन कथा सारस्ततो जगतः अत्युग्रभुरिकर्माणयो नास्तिकारौरभाजनः तेऽपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गतः कामक्रोधमहालोभात् व्याकुलचेतसः तेऽपि तिष्ठन्ति तापसे तपसारस्ततो गतः मनसस् चाजायल्लोभाद्दम्भात् पाखण्डसंश्रयात् सहस्रानवसना चैव ध्यानयोगफलं गतं पण्डितास्तु कलात्रेण रमन्ति महिषाइव पुत्रस्य उत्पादने दक्षा अदक्षा मुक्तिसाधने न हि वैष्णवता कुत्र सम्प्रदाय पुरःसरा एवं प्रलयतां प्राप्तो वास्तु सारस्थले थले अयं तु युगदर्भो हि वर्तते कथदूषणम् अतस्तु पुण्डरीकाक्ष सहते निकटे स्थितः सुतोवाच इति तद्वचनं श्रुत्वा विस्मयं प्रभं गतः भक्तिरुचे वचो भूय सूर्यतां तच शौनकः भक्तिरुवाच सुरर्षे त्वमि धन्योऽसि मद्भाग्येन समागतः साधुरं दर्शनं लोके सर्वसिद्धिकरं परं जयति जगति मायां यस्य कायाधवस्ते वचनरचनमेकं केवलं चाकलय्य ध्रुवपदमपि यातो यत्कृपातो ध्रुवोऽयं सकलकुलसपात्रं ब्रह्मपुत्रं नतास्मे जयति जगति मायां यस्य कायाधवस्ते वचनरचनमेकं केवलं चाकलय्य ध्रुवपदमपि यातो यत्कृपातो ध्रुवोऽयं सकलकुलसपात्रं
कुशलपात्रं ब्रह्मपुत्रं नतास्मि। जय जय श्री पद्म पुराणे उत्तराखंडे श्रीमद्भागवत महात्म्ये भक्तिनारद समागमो नाम प्रथमोऽध्याय। हरये नमः। श्री कृष्ण गोविंद।